तृतीयस्कन्धः अतः प्रथमोऽध्यायः फ्रम् श्लोका 16 फर्स्ट चैप्टर फ्रम् श्लोका 16 स इत्थमत्युल्बणकर्णबाणैः न इत्थमत्तुल्बणकर्णबाणैः भ्रातुः पुरो मर्मसुताडितोऽपि स्वयं धनुर्द्वारि निधाय मायाम् गतव्यथो यादुरुमानयानः स इत्थमत्तुल्बणकर्णबाणैः भ्रातृपुरो मर्मसुताडितोऽपि स्वयं धनुर्द्वारि निधाय मायाम् गतव्यतो यादुरुमानयानः स निर्गतः कौरव पुण्यलब्धः गजाह्वयातीर्थपदः पदानि अन्वाक्रमत्पुण्यचिकीर्षयोर्व्याम् स्वधिष्ठितो यानि सहस्रमूर्तिः पुरेषु पुण्योपवनाद्रिकुञ्जेषु पुरेषु पुण्योपवनाद्रिकुञ्जेषु अपङ्कतो येषु सरित्सरस्सु वपङ्गतो येषु सरित्सरत्सु वपङ्गतो येषु अपङ्क वपङ्गतने अपङ्क आ अपङ्गतो येषु परित्सरत्सु अपङ्गतो येषु सरित्सरत्सु अनन्तलिङ्गैः समलङ्कृतेषु अनन्तलिङ्गैः समलङ्कृतेषु चचारतीर्थायतनेष्वनन्यः चचारतीर्थायतनेष्वनन्यः पुरेषु पुण्योपवनातिकुञ्जेषु अपङ्गतो येषु सरित्सरत्सु अनन्तलिङ्गैः समलङ्कृतेषु चचारतीर्थायतनेष्वनन्यः गां पर्यटन्मेध्य विविक्तवृत्तिः सदा प्लुतो रशयनो वधूतः अलक्षितस्वैरवधूतवेषः व्रतानि चेरे हरितोषणानि
इत्थं व्रजन् भारतमेव वर्षम् इत्थं व्रजन् भारतमेव वर्षम् इत्थं व्रजन् भारतमेव वर्षम् कालेन यावत् गतवान् प्रभासम् कालेन यावत् गतवान् प्रभासम् कालेन यावत् गतवान् प्रभासम् तावत् शशास क्षितिमेकचक्राम् तावच्च शासचिदिमेकचक्र तावच्च क्षितिमेकचक्र क्षितिमेकचक्राम् चिदि क्षितिमेकचक्राम् धन चक्राम् क्षितिमेकचक्राम् एकातपत्रम् अजितेन पार्थः एकादपत्रामजितेन पार्थः एकादपत्रामजितेन पार्थः इत्थं व्रजन् भारतमेव वर्षम् कालेन यावत् गतवान् प्रवासम् तावच्च शासक्षितिमेकचक्रा मे एकादपत्रामजितेन पार्थः तत्रात शुश्राव सुहृद्विनष्टिम् वनं यथा वेणुजवन् हि संश्रयम् संस्पर्धया दग्धमथानुशोचन् सरस्वतीं प्रत्यगियाय तूष्णीम् तस्यां धृतस्योषणसो मनोश्च तस्यां योषनसो मनोच्च तस्यां योषनसो मनोच्च धृतस्योषणसो मनोश्च त्रिदस्योषनसो मनोश्च ऋतो रथाग्ने प्रसितस्य वायोः ऋदोरदाग्नेरसिदस्य वायोः ऋतोक्रताग्नेरसिदस्य वायोः तीर्थं सुदासस्य गवां गुहस्य तीर्थं सुदासस्य गवाङ्गुगस्य तीर्थं सुदासस्य गवाङ्गुगस्य यच्छ्राददेवस्य स आसिषेवे यत्साददेवस्य च आशिषेवे यत्साददेवस्य स आशिषेवे तस्यां त्रिदस्योषणसो मनोच्च पृथोरदाग्नेरसितस्य वायोः तीर्थं सुदासस्य गवाङ्गुगस्य यत्साददेवस्य स आशिषेवे अन्यानि चेह द्विजदेवदेवैः कृतानि नानायतनानि विष्णोः प्रत्यङ्गमुख्याङ्कितमन्दिराणि यद्धर्शनात् कृष्णमनुस्मरन्ति
ततस्त्वतिव्रज्य सुराष्ट्रवृद्धम् तदस्वदिवृज्य सुराष्ट्रमृद्धौ तदस्वदिवृज्य सुराष्ट्रमृद्धौ तौ वीरमत्स्यान् कुरुजाङ्गलांश्च सौवीरमस्यान् कुरुजाङ्गलां च सौवीरमत्स्यान् कुरुजाङ्गलां च कालेन तावद् यमुनाम् उपेत्य कालेन तावत् यमुनामुपेत्य कालेन तावत् यमुनामुपेत्य तत्रोद्धवम् भागवतम् ददर्श तत्रोद्धवं भागवतं ददर्श तत्रोद्धवं भागवतं ददर्श तदस्वदिवृज्य सुराष्ट्रमृद्धौ स्ववीरमत्स्यान् कुरुजाङ्गलां च कालेन तावत् यमुनामुपेत्य तत्रोद्धवं भागवतं ददर्श स वासुदेवानुचरम् प्रशान्तम् बृहस्पतेः प्राक्तनयम् प्रतीतम् आलिङ्ग्य गाढम् प्रणयेन भद्रम् स्वानामपृच्छद् भगवत्प्रजानाम् कच्चित् पुराणो पुरुषौ स्वनाभ्यपाभ्यानुवृत्त्येह किलावतीर्णौ कच्चित् पुराणौ पुरुषौ वृत्त्येककलावदीर्णौ कच्चित् पुराणौ पुरुषौ स्वदाप्यपात्मानवृत्त्येककलावदीर्णौ किलावतीर्णौ आसात उर्व्याः कुशलं विधाय आसाद ऊर्व्या कुशलं विदाय आसाद ऊर्व्या कुशलं विदाय कृतक्षणौ कुशलं शूरगेः कृदक्षिणौ कुशलं शूरगेः कृदक्षिणौ कुशलं शूरगेः कश्चित् पुराणौ पुरुषौ स्वप्नाभ्यपात्मानवृत्त्येक किलावदीर्णौ आसाद ऊर्व्याः कुशलं विदाय कृदक्षिणौ कुशलं शूरगेः कच्चित् कुरूणा परमः सुहृन्नः भामस्य आस्ते सुखमङ्गशौरिः यो वै स्वश्रीणां पितृवद्ददाति वरान् वदान्यो वर तर्पणेन कच्चित्वरूथाधिपतिर्यदूनाम् कच्चित्परूढाधिपतिर्यदूनां कच्चित्परूढाधिपतिर्यदूनां
प्रद्युम्न आस्ते सुखमङ्गवीरः प्रत्युम्नहास्ते सुकमङ्गवीरः प्रत्युम्नहास्ते सुकमङ्गवीरः यं रुक्मिणी भगवतोऽभिलेभे यं रूर्मिणी भगवदो विलेमे यं रूपिणी भगवदो विलेमे आराध्य विप्रान् परमादिसर्गे आराध्य विप्रांस् परमादिसर्गे आराध्य विप्रांस् परमादिसर्गे कश्चित्वरूढाधिपतिर्यदूनां प्रत्युम्नास्ते सुखमङ्गवीरः यं रूपिणी भगवदो विलेभे आराध्य विप्रांस् परमादिसर्गे कच्चित् सुखं सत्त्वत वृष्टिभोजदाशार्हकाणाम् अधिपः स अस्ते यमभ्यसिञ्चच्छतपत्रनेत्रः कृपासनाशां परिहृत्य दूरात् कच्चिद् हरे सौम्य सुतः सदृक्ष कश्चिद्धरे सौम्यसुदः सदृक्ष कश्चिद्धरे सौम्यसुदः सदृक्ष அங்க இஷ் இல்லை கச்சித் கச்சித் ஹரே कश्चित् சௌமிய சுதः சதிருக்ஷ कश्चिद्धरे सौम्यसुदः सदृक्ष कश्चिद्धरे सौम्यसुदः सदृक्ष आस्ते गृणीरथिनां साधु संवः आस्ते घृतिरतिता रथिनां साधु साम्बः आस्ते घृणीरतिनां साधु साम्बः असूतयं जाम्बवती व्रताढ्या वसूदयं जाम्बवती प्रदाढ्या वसूदयं जाम्बवती प्रदाढ्या देवं गुहं योऽम्बिकया धृतोऽग्रे देवं गुगं योऽम्बिकया कृतोऽग्रे एवं गुगं योऽम्बिकया कृतोऽग्रे कश्चिद्धरे கச்சித் கிடையாது கச்சித் இச்சு कच्चित् கச்சி कच्चिद्धरे सौम्यसुदः सदृक्ष आस्ते कृणीरतीनां साधु साम्बः असूदयं जाम्बवती वृदाढ्या देवं गुगं योऽम्बिकया धृतोऽग्रे क्षेमं स कच्चित् युयुधान आस्ते यः फाल्गुना लब्धधनुरहस्यः लेभेञ्च साधोक्षज सेवयैव गतिं तदीयां यतिभिर्दुरापाम् कच्चिद्बुधः स्वस्त्ययन स्वस्त्यननीव आस्ते
कच्चित् बुधः स्वस्य नमीव हास्ते कच्चित् बुधः स्वस्य नमीव हास्ते स्वपल्कपुत्रः भगवत्प्रपन्नः स्वपल् स्वपल्कपुत्रः भगवत्प्रपन्नः स्वपल्कपुत्रः भगवत्प्रपन्नः यः कृष्णपादाङ्गितमार्गपांसुषु यत्कृष्णपादाङ्कितमार्गपांसुषु यत्कृष्णपादाङ्कितमार्गपांसुषु पांसुषु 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 अचे अचेष्टतः प्रेम विभिन्नधैर्यः अचेष्टद प्रेम विपन्नदैत्यः अचेष्टद प्रेम विभिन्नदैत्यः कच्चित् बुधः स्वस्य नमीव आस्ते स्वपल्कपुत्रो भगवत्प्रपन्नः यः कृष्णपादाङ्कितमार्गपांसुषु अचेष्टद प्रेम विभिन्नदैत्यः कच्चित् शिवं देवकभोजपुत्र्या विष्णुः प्रजाया इव देवमातुः या वै स्वगर्भेण दधार देवम् त्रयीयता यज्ञवितानमर्थम् अपि स्पिदास्ते भगवान् सुखं वः अपि स्मितास्ते भगवान् सुखं वः अपि स्मितास्ते भगवान् सुखं वः यः सात्वतां कामदुघो निरुद्धः यः सात्वदा कामदुःखो निरुद्धः यः सात्वदा कामदुःखो निरुद्धः यमामनन्ति स्वः शब्दयोनिम् यमामनन्ति स्म शब्दयोनिम् यमामनस्ति स्म शब्दयोनिम् मनोमयं सत्त्वतुरीयतत्त्वम् मनोमयं सत्त्वतुरीयतत्त्वो मनोमयं सत्त्वतुरीयतत्त्वो अपि स्मितास्ते भगवान् सुखं वो यः सात्वदा कामदुःखो निरुद्धः यमामनन्ति स्म शब्दयोनिम् मनोमयं सत्त्वतुरीयतत्त्वम् अपि स्पिदन्ये च निजात्मदैवम् अनन्यवृत्त्या समनुव्रताये हृदेकसत्यात्मज चारुदेष्टगदादयः स्वस्ति चरन्ति सौम्य श्री हरये नमः।